Hari Om Namaste. Let us chant Srimad Bhagavad Gita, 3rd chapter, Karma Yoga, Shlokas 27 and 28. Prakriteh kriyamanani gunaih karmani sarvashah ahankara vimudhatma kartahamiti manyate tatvavittu mahabaho गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते हरिः ओम्।